श्रीमद्भागवतम् अध षष्ठस्कन्धः अध अष्टमोऽध्यायः नारायणकवचम् 21 श्लोकम्। देवोपराग्ने मधुहोक्रदन्वा सायं त्रितामावधु माधवो मा दोषे कृषिकेश उधातराग्रे निषेधये को वधु बद्मनाभः श्रीवत्सदामा पररात्र ईशक प्रत्यूष ईशो अशिधरो जनार्दनग दामोदरो अव्याद अनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलदिक्मनेमि प्रमत्समन्ताद् भगवत् प्रयुक्तम् धन्दक्ति धन्दक्यरिषैन्यमाशो कक्षं यदा वादसको हुतासग गते असनिस्पर्शन विष्पुलिङ्गे निष्पिण्डे निष्पिण्ड्य जिदप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णय सूर्णयारीन् त्वं यादुधान प्रमद प्रेदमात्रो विशाच विभ्रग्रहघोरदृष्टेन् तरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं दिग्मदराशिवरादिशैन्यम् एष प्रयुक्तो मम चिन्ति चिन्ति चक्षुंषि सर्मञ्जदशन्द्रचादय विषामगोणां हरभावचक्षुषाम् एन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होप्य एव वा सर्वाणि एतानि भगवन् नामरूपास्त्र कीर्तनात् प्रयान्तु संक्षयं सत्यो ये न श्रेय प्रदीपकाः गरुडो भगवान् शोस्त्रः तोमश्चन्दोमय प्रभुः रक्षद्वशेषकृत्सेभ्यो विश्वक्षेण स्वनामभिः सर्वापत्यो हरेर्नाम रूपयानायुधानि नग बुद्धीन्द्रियमनप्राणान् भान्दुभाषत भूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तो नाशम् उपद्रवाः।